अस्तु मान्यः मङ्गलाचरणं ॐ विश्वानि देवसवितर्तुरितानि परासुव यद्भद्रं तन्न आसुव यस्य ज्ञानदया सिन्धोरगाधस्यानघावुनाः सेव्यतामक्षयो धीराः सर्षये चामृताय च नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः मान्यः वयम् अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य प्रथमस्य स्वर्गवर्गस्य श्लोकान् पठन्तः स्मः। तत्र चतुष्पञ्चाशः पाठः अस्माकं क्रमे गतपाठः प्रवृत्तः अभूत्। पञ्चपञ्चाशः क्षन्तव्यः, पञ्चपञ्चाशत्तमः पाठः प्रवृत्तः अभूत्। तत्र अग्निनामसु कानिचन नामानि सप्तार्चिरतमुनाः शुक्रश्चित्रभानुर्विभावसुः शुचिरपित्तम् इत्यादीनि पठितानि। ततः बडवाग्नेः त्रीणि नामानि और्वस्तु बाडवो बडमानवः इति इमानि च पठितानि। ततः एषः षट्पञ्चाशः श्लोकः पञ्चपञ्चाशः च पाठः प्रवृत्तः अभूत्। इदानीं तावत् अस्माकं क्रमे तत्र षट्पञ्चाशः पाठः आरब्धः भवति। सप्तपञ्चाशं च श्लोकं वयं पठामः। आम्। वह्नेर्द्वयोर्ज्वालकीलावर्चिहेतिः शिखा स्त्रियाम् इति पञ्च ज्वालायाः नामानि वर्तन्ते। ततः द्वे अग्निकणस्य नामानि त्रिषु स्फुलिङ्गोऽग्निकणः इति। सन्तापस्य च द्वे नामानि सन्तापः सञ्ज्वरः समौ इति। इमानि पठनीयानि सन्ति। तत्र आदौ ज्वालायाः पञ्चनामानि पश्यामः। भवन्तः फलकं द्रष्टुं शक्नुवन्ति खलु? आं महोदय, द्रष्टुं शक्नोमि। सम्यक्। एकक्षणम्। वह्नेः नाम वह्निः यः वर्तते तस्य वह्नेः या ज्वाला अथवा शिखा अग्निशिखा इत्युच्यते खलु भवति, तस्याः अत्र कानिचन नामानि वर्तन्ते। पञ्चनामानि सन्ति। तत्र आदौ कथयति नाम वह्नेः इमानि नामानि इति प्रायो वादः। नाम इति प्रायेण उच्यते। वस्तुतः वह्नेः एव इमानि नामानि इति नास्ति इति भावः। यतोहि एतेषु कानिचन नामानि अन्येषु अर्थेषु अपि दृश्यन्ते। यथा हेतिः इति अस्ति। स्याद् आयुधज्वाला सूर्यतेजस्सु योषिति इति दर्शनात्। नाम यथा वह्नेः नामसु एतानि नामानि यानि परिगणितानि तेषु हेतिः इति एकं नाम वर्तते। तस्याः तस्य हेतिशब्दस्य आयुधम् इति अर्थः, ज्वाला अर्थः, सूर्यः अर्थः, तेजः अर्थः, योषित् अर्थात् स्त्री इति अर्थः तत्र दृश्यते इति। भवन्तः स्मरेयुः, भवतां सहपाठिनी एका आसीत्। सा केन्सर् रोगेण दिवङ्गता। का महोदय? विजया हेथिराजन्, वंशीजी स्मरति? आम् आम् आम्, हेतिराजन्। आं जानामि। तस्याः नाम स्मरामि। नाम हेति इति शब्दः तस्याः नाम्नः नाम उपनाम्नि एषः शब्दः प्रयुक्तः आसीत्। तत् प्रायः एथिराजन् इत्यस्य एवं वा? आम् तर्हि न आम् जाने, तर्हि न जाने। यतः भवन्तः आधिक्येन जानीयुः, भवन्तः दाक्षिणात्याः। भवती तु तमिलदेशीया विजया महोदय खलु? आम् आम्। अतः भवती अधिकं जानीयात्। अस्तु, भवतु। हेतयः वयं पठितवन्तः आम्। गतमासे। अस्तु तत्र विष्णोः पञ्चहेतयः इति। अस्तु अस्तु अस्तु, समीचीनं। हा, तर्हि
न एतत् कुतः स्मरामि नाम सा कदाचित् परिचयसमये यदा कक्षासु प्रविष्टा आसीत् तदा नाम विलिख्य प्रेषितवती आसीत् तदा स्पेलिङ्ग् मध्ये HETI इति किमपि आसीत् अतः एवमेव स्मृतं परन्तु अधिकः रूढः व्यवहारः कः तत्तु भवन्तः एव जानीयुः तत्प्रदेशीयाः अस्तु प्रकृतमनुसरामः अत्र किं कथयति नाम वह्नेः इमानि नामानि इति तु प्रायो वादः वर्तते नाम प्रायेण इदमुच्यते वस्तुतः तथा नास्ति एते शब्दाः अन्येषु अपि अर्थेषु दृश्यन्ते एतेषु विद्यमानाः केचन शब्दाः अन्येषु अपि अर्थेषु दृश्यन्ते तेषु यथा हेति शब्दः आयुधादिषु अर्थेषु अपि दृश्यते इति भावः आ, तर्हि प्रथमः शब्दः तत्र वर्तते ज्वाला अपि च कील तत्कृते कथयति द्वयोः ज्वालकीलौ इति नाम ज्वालशब्दः कीलशब्दश्च द्वयोः लिङ्गयोः भवति स्त्रीलिङ्गे पुल्लिङ्गे च लिङ्गद्वयमपि प्रयुज्यते Mm, आ, तर्हि तस्य विग्रहः उच्यते ज्वलति ज्वलनं प्राप्नोति अथवा ज्वलनं भवति येन अथ अत्र ज्वलति अत्र नाम ज्वल इति धातुः भवति तस्मात् अत्र किञ्चित् पाठः लुप्तः अस्ति तथापि अत्र पाठान्तरं दृष्ट्वा वदन्नस्मि ज्वलितिकसन्तेभ्यो णः इति अष्टाध्याय्याः एकं सूत्रं वर्तते तेन ज्वलधातोः णप्रत्ययः भवति तस्य अवशिष्यते ज्वल ततः प्रकृते स्त्रियां टाप् mm, ज्वल इति अस्ति खलु ततः ण इत्यस्य अवशिष्यते ज्वल इति जायते ततः टाप् भवति अजाद्यतष्टाप् इत्यनेन ज्वल ज्वाला इति रूपं सिद्धं भवति ज्वलति ज्वलति इति अस्ति खलु सम्यक् तर्हि अत्र णप्रत्यये महोदय परतः लिट् लिट् कारणात् महोदय अत्युक्ताय इति। तदेव वदन् उग्धः वृद्धिः कुतः न स्यात् इति प्रश्नः उदेति एषः धातु अदन्तः तु नास्ति खलु पश्यामः एकवारं धातुपाठे ज्वल ज्वलदीप्तौ न भ्वादौ एव अस्ति अदन्तः तु नास्ति अदन्तः यदि नास्ति तर्हि अत उपधायाः इत्यनेन उपधा वृद्धिः कथं वार्येत इत्यस्ति महोदय प्रश्नः मूल पाठे ज्वाल इत्येव महोदय। सत्यं सत्यं सम्यक् भवता गृहीतम् ज्वलः नास्ति खलु सम्यक् अहमेव भ्रान्तः सम्यक् तत्र उपधावृत्तिः भवति एव तर्हि अत उपधायाः इत्यनेन ज्वाल अज्वाल ततः टाप ज्वाला एवं खलु स्पष्टं खलु तत्र शब्दः एव ज्वाला ज्वाला अस्ति किल महोदय सत्यं ज्वलना अस्ति सत्यं तत्र मया अवधानं न कृतं ज्वालः स्त्रियां ज्वाला पुल्लिङ्गे ज्वालः स्त्रियां ज्वाला यतः लिङ्गद्वये अपि भवति खलु एतत् अतः पुनः कील अग्निशिखायाः अन्यत् नाम कीला इत्यपि भवति कीलः इत्यपि भवति तत्र कथयति कीलबन्धे अत्र पाठः लुप्तः अस्ति न लुप्तः अस्ति वा स्त्रियां टाप् इति आगतं खलु तदनन्तरं न लुप्तः नास्ति कीलबन्धे एवमेव अस्ति पाठः अग्रे कीलबन्धे अत्र किञ्चित् लुप्तः अस्ति अत्र कीलति एवमस्ति अग्रे कीलति नाम बध्नाति बन्धार्थे अस्ति
तर्हि इगुपधज्ञा व्रीकिरः कः इत्यनेन सूत्रेण कप्रत्ययः भवति कीलका का एतस्य अ अवशिष्यते कील अ कीलः इति पुल्लिङ्गे सिद्धः भवति स्त्रियां तत्र टाप् भवति कीला इति रूपं सिद्धं भवति स्त्रियां टाप् इति अस्ति अत्र 414 अष्टाध्यायी ज्वलति इति ज्वाला वा महोदय? आम् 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 ज्वलति अस्तु। ज्वलित इति ज्वाला अथवा ज्वालः ज्वाला। कीलति इति कीला अथवा कीलः एवमस्ति नाम कील इति धातुः अर्थः कः अस्ति महोदय? बन्धः बन्धे। बन्धः परन्तु बन्धार्थे तत्र अग्नेः नामानि कथं भवति? अग्नेः नामानि अग्नेः शिखायाः नामानि इमानि आग की जो लपट होती है ओ शिखा अस्ति, अस्तु अस्तु। अग्निशिखा वह्नेः नामानि न सन्ति वह्नेः या ज्वाला भवति कीला अग्निकीला इति वदन्ति, अस्तु अस्तु समीचीनम्। एवमस्ति अपि च कदाचित् धातोः अर्थः शब्दमनुसरेत् इत्यपि नास्ति अनेकार्थाः धातवः भवन्ति इति अस्ति खलु एवं खलु आम् अग्रे आम् आम्। कीलोऽग्नितेजसि कीलशब्दः अग्न्यर्थे अपि अस्ति तेजोऽर्थे अपि अस्ति कर्पूरार्थे अपि अस्ति स्तम्भार्थे अपि अस्ति शङ्कुः इत्यर्थे अपि अस्ति अ, की अत्र हेति कथं युज्यते महोदय? तद् आगमिष्यति अग्रे तद्विषये पठामः अस्तु। सः शब्दः परन्तु तमिळ् भाषाम् इदानीम् अन्विष् अन्- अन्वेषणं कृतवती, अन्विष्टवती अन्विष्टवती। तत्र यति इति अस्ति। यति इत्युक्ते यति शिवस्य यतिः नाम सन्न्यासी अथवा शिव सन्यासी शिवस्य नाम। अस्तु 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 तर्हि अ, कीलशब्दः अन्येषु अपि अर्थेषु प्रयुज्यते ते अर्थाः अथवा ते शब्दाः अत्र उक्ताः वर्तन्ते शङ्कौ कीला रतहतावपि रतहतिः कीला रतहतौ अपि रतहतिः का इति द्रष्टव्यम् अन्यः कोशः द्रष्टव्यः अथवा अमरकोशे एव अन्यत्र स्यात् इति हैमः एवमपि पाठः दृश्यते नाम हैमकोशे एवं दृश्यते अस्तु अग्रिमः अस्ति शब्दः अर्चिः अत्र पश्यन्तु हम्म, तर्हि तद्विषये कथयति अर्च्यते अर्चपूजायाम् इति धातोः तत्र अर्चि शुचि हुसृपिच्छा छादि छादिच्छर्दिभ्यः इसिः छादि अत्र पाठः लुप्तः अस्ति छादिच्छर्दिभ्यः इसिः एतेन इसि प्रत्ययः भवति अर्चधातोः तस्य इस् अवशिष्यते इकारः उच्चारणार्थः अर्च इस् अर्चिस् अर्चिः अर्चिषि अर्चींषि नपुंसकलिङ्गे स्त्रीलिङ्गे अपि भवति अर्चिः अर्चिषौ अर्चिषः एवं रूपाणि स्त्रीलिङ्गे भविष्यन्ति ज्वालार्थे अर्चिः सान्तः नाम सकारान्तः एषः शब्दः कथम् अस्ति इति तु वयम् अधुना कथितवन्तः एव इनि तु इदन्तोऽपि नाम औणादिकः इनि प्रत्ययः यदि क्रियते सर्वधातुभ्यः इन् तदा तु इकारान्तः अपि अर्चिशब्दः भवति अ, नाम अर्च इन् इनः इ अवशिष्यते अर्चि तदा तु मतिशब्दवत् रूपाणि अर्चिः अर्ची अर्चयः एवम् एवमस्ति अग्रे किं कथयति हा तत्र इकारान्तोऽपि अर्चिशब्दः अस्ति नाम सकारान्तोऽपि अस्ति स्त्रीलिङ्गे इकारान्तोऽपि अस्ति तत्र प्रयोगमपि दर्शयति किम् अग्नेर्भ्राजन्ते अर्चयः इति श्रुतेः नाम ऋग्वेदे अस्ति एवं प्रयोगः अत्र पश्यन्तु इति श्रुतेः तत्र ऋग्वेदे एषः प्रयोगः कृतः अस्ति अहं पाठान्तरं यत्र पश्यन्नस्मि तत्र ऋग्वेदसन्दर्भः अपि अस्ति हम्म। महोदय तत्र अर्चिः अर्चिस् द्वयोः अर्चिस् एव अस्ति किल? तत्र प्रातिपदिकम् एकः एव शब्दः अस्ति किल? न न उभयथा सिद्धिः भवितुमर्हति इति उक्तवान् सः पश्यन्तु अत्र किमुक्तम् हा अर्चिर्हेतिः
हम्म इदानीम् अर्चिस् यदि अस्ति तदा प्रथमविभक्तेः एकवचने अर्चिस् सु हलन्यादिना सोर्लोपः सस्य ऋतुविसर्गे अर्चिः इति सिद्ध्यति। सत्यम् यदि इकारान्तः इन् प्रत्ययान्तः शब्दः अस्ति तर्हि तु मतिः यथा तद्वत् अर्चिः। ओ एवं वा अस्तु अस्तु अत्र पश्यन्तु अर्चिस्। अत्र पश्य अच्छा ये तो धातु पाठ है, शब्द पाठ देखना है। अर्चिस्, हाँ पश्यन्तु नपुंसकलिङ्गे अपि अस्ति स्त्रीलिङ्गे अपि अस्ति स्त्रीलिङ्गे शोभा शकारान्त मूर्धन्ये अग्निज्वाला शकारान्त अर्चिः अर्चिषौ अर्चिषः एवं। अस्तु अस्तु नपुंसकलिङ्गे अर्चिः अर्चिषि अर्चींषि एवं रूपाणि भवन्ति। अस्तु महोदय हाँ, मतिवद् नास्ति खलु? मतिवत् अपि अस्ति, उभयतः अस्ति। अर्चिः मतिवत् अस्ति किल महोदय हाँ, अर्च् अर्चि इति इकारान्तः चेत् मतिवत्, हम्म, अर्चिस् इति सकारान्तश्चेत् तर्हि हलन्तशब्दवत्। हलन्त शब्द आशिः, आशिः तु दीर्घ ईकार। आशीः आशिषौ आशिषः, आशीः हाँ, तत्र भिन्नः काचित् व्यवस्था किञ्चित् भिन्नः अस्ति। प्रायशः समानानि रूपाणि सन्ति, क्वचित् भेदः एवम् अस्ति मन्ये। ततः अस्ति हेतिः इति शब्दः। आम्, न अग्रे किम् उक्तवान्, स्त्रियामिति अर्चिः अर्चिरादिभिः सम्बध्यते, हा हा हा, श्लोके अत्र पश्यन्तु, स्त्रियामिति पदम् अर्चिः इत्यादिभिः सम्बन्धं स्था भजते, न तु ज्वालकीलौ, यथा तत्र तु द्वयोः इत्युक्तमेव, न ज्वालकीलयोः लिङ्गव्यवस्था उक्ता। हेतिः इत्यतः आरभ्य स्त्रियाम् इत्युक्तम् इति भावः श्लोके। तत्र अर्चिषः ज्वालाभासोर्नपुंस्यर्चिः। एक मिनट। हम्म, एवम् एवम् एवम्। हा, अस्तु, नाम तत्र अर्चिषः नाम अर्चिस् यदस्ति तत् ज्वालाभासोः, ज्वालाभास भास नाम भासौ भासः, तद् दीप्तिः। ज्वालार्थे भाः इत्यर्थे च नपुंसि अर्चिः, नपुंसकलिङ्गे अर्चिः इति क्लीबत्वमपि वक्ष्यते, नाम अस्य नपुंसकलिङ्गत्वमपि अग्रे वदिष्यामः इति कथयन् अस्ति ग्रन्थकारः। नपुंसि अर्चि तर्हि पुंसि सप्तमी विभक्तेः एकवचनं भवति खलु, न पुमान् न पुमान् नपुंसि। अस्तु, नपुंसि इति प्रयोगः युज्यते वा अपुंसि इति वा वक्तव्यम्। नभ्राण्णपान् इति सूत्रं यद्यपि नकारस्य प्रकृतिभावं करोति, क्षणमेकम् अन्यत्र गच्छन् अस्मि, मम शङ्का काचित् जाता अस्ति। अत्र पश्यन्तु, सूत्रः किं तत्, नभ्राण्णपान् वेदान, एकक्षणं, भ्राण्णपान्न अत्र न भ्राण्णपान्न वेदानासत्या न चिनकुलन नपुंसकशब्दः अस्ति, नपुंस शब्दः तु नास्ति खलु। अस्तु, तर्हि न इति नयभिन्नम् अपि एकम् अव्ययम् अस्ति, नाम मया किं तत्र क्लेशः कुत्र अस्ति महोदय न कः अस्ति, अवगतवती वदामि मम शङ्का का जाता नाम पुंसि इति पुंसशब्दस्य सप्तमी विभक्तेः एकवचने श्रूयते खलु। आं महोदय पुंसि इति अस्ति किल नपुंसके इति भवति खलु। तत्तु सः तु नपुंसकशब्दः, मया उच्यते हम्म। पुंसशब्दः अस्ति, पुमान् पुमांसौ पुमांसः एवं रूपाणि भवन्ति खलु। पुंसि इति सप्तम्यन्ते अस्ति किल हा, सप्तमी एकवचने पुंसि इति भवति, तर्हि अत्र एतेन न पुंसि नपुंसि इति प्रयोगः कृतः, नाम ज्वालाभासोः
नपुंस ज्वालाभासोः नपुंसि अर्चिः। अर्चि नाम नपुंसि अर्चि नाम नपुंसकलिङ्गे अर्चि शब्दः नपुंसकलिङ्गे अपि भवति इति अग्रे क्लीबत्वं वक्ष्यते, अग्रे क्लीबत्वं वयं वदिष्यामः इति। अपुंसि इत्युक्ते स्त्रीलिङ्गशब्दः इति विवक्षितः आम्, वा न? अपुंसि इत्युक्ते स्त्री अपि च नै अर्थे प्रयुक्तः अस्ति किल महोदय, तत्र आम्, न? आम्, तदेव नयः नपुंसि इति चेत् तर्हि न लोपो नयः इत्यनेन नकारस्य लोपः खलु स्यात्, तर्हि अपुंसि इति स्यात्। तथा न ब्राह्मणः अब्राह्मणः, अब्राह्मणः, अस्तु अस्तु। तद्वद् न पुंसि न लोपो नयः इत्यनेन नकारलोपं कृत्वा नपुंसि अपुंसि, अपुंसि इति अपुंसि भवति। इति स्यात् हा, इति मम तर्हि शङ्का जाता। ओ एवं वा, अस्तु तर्हि अस्तु। तत्र नयः प्रकृतिभावार्थम् एकं सूत्रमस्ति नभ्राण् नपान्न इति, तेन नपुंसक् इत्यत्र नयः प्रकृतिभावः क्रियते, अतः नपुंसक् इति प्रयोगः भवति, अपुंसक् इति प्रयोगः न भवति, अन्यथा तत्रापि न लोपो नयः इति स्यात् इति खलु। परन्तु हा, सूत्रे निपातनवशात् अत्र पश्यन्तु, निपातनवशात् अत्र नकारस्य न लोपो नयः इत्यनेन नकारः न लुप्यते, तस्य प्रकृतिः प्रायः समासः नास्ति इति चिन्तयन्तः स्मः। न पुंसि इति पृथक् अपि भवितुम् अर्हति किल महोदय? यदि पृथक्। समासः अस्ति, परन्तु तथा चेत् एतेन किञ्चित् तत्र व्यवधानं दातुं। व्यवधानं ज्वाला करणीयम्। आभासोः न पुंसि अर्चिति इति अपि वक्तुं तथा शक्नुमः चेत् किल? किञ्चित् व्यवधानं करणीयं, परन्तु एतत् मिलितमेव दृश्यते। तर्हि अस्तु। यदि मिलितम् अस्ति तर्हि अपि उपायः अस्ति एकः। न इति नयभिन्नमपि, नयभिन्नम् एकम् अव्ययं न इत्यपि अस्ति। एकः तु अस्ति ञित्, तत्र ञकारस्य इत् संज्ञा भवति नै इति अस्ति। नै, तद्भिन्नमपि एकमस्ति न, तत्तु अव्ययम्। तदपि अव्ययं नै अपि अव्ययम्। न यदस्ति तत् नै नास्ति, नाम एकः ञित् अस्ति एकः ञित् नास्ति, यः ञित् नास्ति तस्य लोपः न भवति। तस्य न लोपो नयः न हा, इति न भवितुमर्हति, सत्यं सत्यं। तत् नपुंसि इति भवितुमर्हति इति एकः मम विचारः आगतः। कुतः इति चेत् किमर्थं स्मरामि, मम पूज्यपादाः गुरवः स्मर्यन्ते, अहं कुतश्चित् श्रुत्वा श्रुत्वा नपुंसि इति प्रयोगं कर्तुम् आरब्धवान्, तैः अहं वारितः, भोः नपुंसि इति न भवति भोः, नपुंसके इति वदतु अथवा अपुंसि इति वदतु। तदा मम अल्पमतिः आसीत्, प्राक्शास्त्रीप्रसङ्गः स्मर्यते मया, अतः इदानीं बुद्धौ आगच्छति यत् नय अत्र समाधानद्वयम् आयाति, एकं तु व्यवधानम् अत्र भवेत् इति, अपरञ्च नैभिन्नम् अपि अव्ययमस्ति खलु न इति, तत्र तु न लोपो नयः इति न प्रवर्तते, तत् स्वीकुर्याम इत्यपि बुद्धौ आयाति, अत एव नैकधा इत्यादयः प्रयोगाः सिद्ध्यन्ति, न लोपो नयः इत्यत्र कौमुद्यां काशिकायाम् एष विचारः अस्ति। नैकधा वस्तुतः अत्र न एकधा, यदि नय स्वीकृतः तर्हि न लोपो नयः स्यात्, तस्मान् नुडचि इत्यनेन नुडागमः स्यात्, अनेकधा इति स्यात्। सत्यं सत्यं। परन्तु तत्र उच्यते सिद्धान्तः, तत्र न इति यः अस्ति सः न नैभिन्नम् अव्ययं वर्तते इति। अस्तु भवतु, अहं गुरुभिः सह चर्चां करिष्यामि न एकवारं। नैकः न एकः नैकः इति अपि दृष्टं किल महोदय हा तत्र? नैकः तदेव हा, तत्र नै इति नास्ति, तदेव नकारः केवलं न इति एव अस्ति, एव- तदेव। एव- तथैव मन्ये। तस्य लोपः न भवति नै सूत्रेण किल महोदय? न आम्। लोपो नै इत्यनेन, अस्तु, अतः तत्र अर्चिर्मयूखशिखयोः एवमपि क्वचित् दृश्यते इति एषः कथयति। अर्चिर्मयूखशिखयोः एकः इति हैमः अत्र नास्ति, अन्यत्र पाठं पश्यन्नस्मि, हैम हैमकोशः कश्चन अस्ति, तत्र एवमस्ति। अस्तु, महोदय अर्चि मयूर शिखयो इति अस्मिन् सन्दर्भे किं समन्वयः अस्ति? लिबे अस्ति? अर्चिशब्द मयूखार्थे किरणार्थे शिखार्थे अपि प्रयुज्यते इति भावः, प्रक्षिप्तांशः एषः।
कस्मिन् लिङ्गे? लिङ्गं तु अत्र न उक्तं चेत् पूर्वं या लिङ्गव्यवस्था अस्ति सा एव अत्र ग्राह्या। न, स्त्रीलिङ्गम्। अस्तु। यतः हैमग्रन्थस्य उद्धरणमेतत् अस्ति इति अहं पाठान्तरं पश्यन् अस्मि। अत्र लिङ्गं न दृश्यते, अतः स्त्रीलिङ्गमेव भवतु। अथवा मयूखार्थे शिखार्थे अन्यत्र लिङ्गनिर्देशः क्वचित् लक्ष्यते चेत् तर्हि तत् पश्यामः, पश्यन्तु। अग्रिममस्ति हेति। हिनोति हन्ति वा। हि धातुः अत्र भवति। आम्, हि धातु गत्यर्थकः अस्ति खलु, हि गतौ। ऊति यूति ऊति यूति ऊति यूति जूति साति हेति कीर्तयश्च एतत् सूत्रम् अस्ति इत्यादिना तिन्नन्तो निपातितः। तत्र दोषः जातः अस्ति, तिन्नन्नो जातमस्ति, तथा नास्ति। तिन्नन्तो निपाति नाम तिन्नन्तः एषः शब्दः निपात्यते, नाम तिङ्कित् खलु, अतः गुणः न स्यात् धातोः, हिति इति स्यात्। तथापि निपातनवशात् किति क्तिनि परतः अपि नीति चैति निषेधः न प्रवर्तते, गुणः भवति हेति इति रूपं सिद्धं भवति इति भावः। समीचीनं। ततः ज्वाला अस्त्र सूर्यांशुषु, नाम एषु लिङ्गेषु अपि एषु अर्थेषु अपि हेति शब्दः दृश्यते। ज्वालार्थः तु अस्ति एव पठ्यमानः, अस्त्रार्थे पुनः सूर्यांशु अर्थे इति। ततः अग्रिमः शब्दः भवति मन्यः शिखा इति। शेते शीङ् धातुः अस्ति, शीङः किध्रस्वश्च इति ख प्रत्ययः। शी ख अनेनैव सूत्रेण च ह्रस्वः अपि भवति। शिख अजाद्यतष्टाविद्यनेन टाप् आ अवशिष्यते, शिखा। ततः विभक्तिकार्ये कृते शिखा इति रूपं सिद्धं भवति। शिखा ज्वाला बर्हि चूडाल चूडालाङ्गल लाङ्गल अग्रे किमस्ति क्यग्र लाङ्गल क्यग्रमात्रके चूडाला क्यग्र किं स्यात्, अथवा अहं विच्छेदं सम्यक् न पठन् अस्मि, पश्यामि एकवारं कल्पद्रुममपि पश्यामि। न, एतादृशः तु शब्दः नास्ति कोऽपि। तर्हि बर्हि चूडा लाङ्गलक्य एवं स्यात् वा? लाङ्गलकौ हाँ, अग्रमात्रके न, न कौ कुत्र अस्ति, तथा नास्ति। के लाङ्गलके लाङ्गलकी, लाङ्गलकी तु नास्ति किमपि। एकः Yeah. कोशः कोशः लाङ्गल लाङ्गलकी लाङ्गलक तु अस्ति, लाङ्गल इका अकी एषः वदति किमपि अत्र पश्यन्तु। लाङ्गलिका इत्यपि अस्ति, लाङ्गलकी इत्यपि अस्ति। तर्हि तु अस्तु, किञ्चित् तु लब्धं हिण्ट्। लाङ्गलकी इति अस्ति तर्हि तु लाङ्गलकी प्लस् अग्रमात्रके, नाम एषेषु अर्थेषु अपि शिखा इति दृश्यते। विस्तारार्थं लाङ्गलिकी किं भवति अथवा अग्रमात्रकं किं भवति कोशान्तरं पश्यामः। अस्तु, एतानि पञ्चनामानि ज्वालायाः वर्तन्ते। लाङ्गलकी इत्युक्ते दण्ड इति वा महोदय? तदेव स्यात्, तस्य अग्रभागः इति वा? एवमपि समन्वयनं भवितुमर्हति। यथा हलं भवति खलु, भूमौ हलं स्थाप्यते, एवं किमपि तथा एवं पुनः उपरि तस्य एवं दण्डः भवति, पुनः कृषकस्य हस्तेन ग्रहणाय एवं तद्भवति।
तद् वृषभयोः स्कन्धे एवम् अग्रदण्डः स्थाप्यते एषा लाङ्गलिकी स्यात् वा इति एषा यत् कृषकः हस्तेन यद् गृह्णाति अतः द्रष्टव्यम् एवं खलु पञ्चज्वालायाः नामानि तर्हि ज्वाला नाम्ना तत् शिखा इत्यस्य अर्थः वा? आम् शिखा एतस्य शिखा इति शब्दः एतेषु अर्थेषु अपि हा, प्रयुज्यते इति भावः अस्तु। बर्हि इत्युक्ते मयूरः। हा बर्हि शब्दः पूर्वमागतः वा इति स्मरम् कुत्रापि दृष्टं बर्हि। कुशार्थे इति अग्नेः पर्याय अग्निपर्यायेषु सत्यम् इत्युक्ते महोदय शिखा इति शब्द अग्ने इति पर्याय अपि अस्ति एवम् पुनः हाँ, ज्वाला इति अपि पर्याय अस्ति इति मेदिनीकोशे अस्ति एतच्च अपि च अस्तु मेदिनीकोशे एवमपि उच्यते मेदिनी इत्यपि कश्चन कोशः अस्ति एवञ्च ज्वालायाः पञ्चनामानि पठितानि ज्वालानाम्ना अत्र हिमाचले एकं विश्वप्रसिद्धं मन्दिरमस्ति भगवत्याः ज्वालादेवी इति डिस्ट्रिक्ट् काङ्गडा मध्ये प्रायः विश्वप्रसिद्धमस्ति तद् भूमितः स्वतः एव ज्वालाः उत्पद्यन्ते तत्र अधुनापि न भगवती ज्वालारूपेण तत्र विराजमाना अस्ति इति भक्तानां श्रद्धा भूमेः ज्वाला निर्गच्छति प्रायः विश्वस्मात् अपि जनाः आगच्छन्ति अपि च अत्यन्तं प्रसिद्धस्थलमस्ति कदाचित् भवन्तः अवश्यम् आगच्छन्तु अ, तत्र तद्देवालयस्य कथाः अपि सन्ति अकबरः धूर्तः एकां नाम अत्र अ, व्यासनदीतः एकां कूल्यामेव आनीतवान् कूल्या नाम पानी की नहर को बना करके लाया कि मुझे इन ज्वालाओं को बुझाना है जलस्य पातेन तद् निर्वापिताः भवन्ति स जलं स्थापितवान् चेदपि ताः ज्वालाः तत्र नाशं न गताः एवमेव अस्ति कथा परन्तु अत्यन्तं प्रसिद्धं स्थलमस्ति अस्तु ज्वालादेवी स्मृता अग्रे गच्छामः त्रिषु स्फुलिङ्गोऽग्निकणः इति नाम तत्र अग्निकणस्य नामद्वयम् अस्ति स्फुलिङ्गः अग्निकणः एतत् लिङ्गत्रये अपि भवति लिङ्गेपि स्त्रीलिङ्गेपि नपुंसकलिङ्गे इति भावः स्फु इति अनुकरणशब्दः स्फुना भूतकारेण लिङ्गति स्फु इति कस्य अनुकरणं वयं इति कुर्मः खलु चुल्लिकायां यदा अग्निं ज्वालयामः तदा इति मुखेन भूत्कारं कुर्मः तस्य एव नाम स्फु इत्यपि भवति अव्यक्तः शब्दः स अनुकरणशब्दः तेन लिङ्गति नाम गतिं प्राप्नोति वयं भूतकारं कुर्मः तदा सः अग्निकणः उत्तिष्ठति विना भूतकारेण न उत्तिष्ठति अथवा पाषाणयोः परस्परं घर्षणेन वा उत्तिष्ठति लौहादिधातूनां परस्परेण घर्षेण वा गतिं प्राप्नोति अतः लिगि इति अ, इदित् धातुः अस्ति इदितोनं धातु इत्यनेन समागमः भवति लिङ् इति जायते स्फु इति उपपदे लिङ् इति धातोः नन्दिगृहजादिभिः लुणिन चैतन्येन अच् प्रत्ययः भवति स्फुलिङ्ग इति जायते ततः स्त्रीलिङ्गे तु स्फुलिङ्गा पुल्लिङ्गे स्फुलिङ्ग नपुंसकलिङ्गे स्फुलिङ्गम् स्फुलिङ्गा जाता भवति नाम जात्यर्थे अपि स्फुलिङ्गा इति शब्दः प्रयुज्यते अजादितष्टावितेन टा प्रत्ययः क्रियते तत्र स्फुलिङ्गा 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 स्फुलिङ्गम् एवमत्र रूपाणि भवन्ति महोदय अग्निकणः इत्यत्र तु षष्ठी समासः तावदेव अग्नेः कणः अग्निकणः जातम् इति स्फुलिङ्गस्य नाम द्वयमस्ति समीचीनम् महोदय तत्र इति अनुकरणशब्दः इत्युक्ते किम् अस्ति? स्फु अनुकरणशब्दः नाम अव्यक्तस्य शब्दस्य अस्माभिः अनुकरणं क्रियते आ, इत्- न अव्य- अवगतम्। वदामि यथा पाणिनीये एतद्
आगच्छति अस्माभिः सन्धिप्रकरणे पठितमस्ति अव्यक्तानुकरणं स्यात् इतौ इत्यादीनि सूत्राणि वर्तन्ते वदामि यथा अ, केचन शब्दाः यथा डमरू कथं करोति ओ, अस्तु अस्तु हा किमपि सूत्रम् अस्ति किल अनुकरणशब्दस्य अस्ति अस्ति अनुकरणशब्दानादाय बहुविधः व्यवस्था पाणिनीया अस्ति सन्धिप्रकरणे अस्माभिः पठितमस्ति पट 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 किमपि अस्ति। एवं पटपटा करोति पटदिति इति पटत् पटिदिति इत्यादीनि रूपाणि साध्यानि वृक्षः पतति यदा पटत् इति शब्दः जायते खलु अतः कश्चन किमपि वस्तु पतति सूत्रं किमस्ति महोदय तत्र तत्र शब्द अव्यक्तानुकरणस्यात् इतौ हा हा सत्यं तत्र सत्यं। लप्स्यते विवरणं सन्धिप्रकरणे पठितमस्ति तर्हि यथा डुग् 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 डु इति डमरू करोति सः व्यक्तः शब्दः वयं तस्य अनुकरणं कुर्मः कथने अथवा लेखने ड उ ग डुग् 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 एवम् एवं यदा वयं चुल्लिकायां फूत्कारं कुर्मः हा, तस्य अनुकरणम् अत्र कृतम् अस्ति स्फू कदाचित् फूत्कारेण एवमपि जायते एवमपि जायते तदा तस्य अनुकरणम् अत्र कृतम् अस्ति तावदेव महोदय सूत्रं पुनः वदति वा अनुकरण किमस्ति। पश्यतु बहुविधम् अहं दर्शयामि केवलं भवती यदि अनुकरणमित्यपि टैप् अत्र करोति बहूनि सूत्राणि आगमिष्यन्ति अष्टाध्यायी तत्र किं वदामि सूत्रं अनुकरण स्यात् इतौ अव्यक्तानुकरणं स्यात् इति। अत्र पश्य अव्यक्तानुकरण स्यात् इतौ करण अत्र पश्य अनुकरण अन् इति अत्र पश्य अनुकरणं पञ्चमाध्याय च अनुकरणं च अनिति अनुकरणा परम् अव्यक्तानुकरणात् व्यजवरार्थादीनरूढात् डाच् इति अस्ति वा न अव्यक्तानुकरणं स्यात् इतौ षष्ठाध्यायस्य सूत्रं वा महोदय बहुत्र षष्ठाध्यायस्य अनुकरणचर्चा अस्ति अस्तु अस्तु इमिटेशन् इति अर्थः वक्तुं कस्मिन् अर्थे इमिटेशन् इति वदामः वा तत्र आम् अनुकरणम् इत्युक्ते आङ्ग्लभाषा इमिटेशन् इति वदन्ति आम् आम् तथा भवितुमर्हति कापी अ सौण्ड् अस्तु इमिटेशन् अस्तु आम् मीनिङ्ग्लेस् परन्तु कापी अ सौण्ड् हा तत्रापि अतः अस्ति आम् इमिटेशन् इति आङ्ग्लभाषायाम् उच्यते अनुकरणम्। अस्तु इमिटेशन् समीचीनम् अहमपि महोदय अत्र अत्र स्फुलिङ्ग् इति उपपत्समासः वर्तते। आम् आम् इमिटेशन् अहमपि एकं शब्दं नूतनं ज्ञातवान् धन्यवादः सन्तापः सञ्ज्वरः समौ इति सन्तापस्य नाम द्वयमस्ति अन्तः सन्तापः जायते खलु ज्वरादिकारणात् वा अथवा चित्तक्लेशकारणात् वा सन्तापयति इति सन्तापः तपसन्ताप समुपसर्गपूर्वकात् तपसन्तापे इति धातोः नन्दिग्रहीवजादिभिरुणिन च हितेन अच् प्रत्ययः भवति सन् एकक्षणम् णिजन्तात् णिजन्तात् संतपणिच् उपधः वृद्धिः सन्ताप इ सन्तापि अच् सन्तापि हा ततः णेर्निटि णेर्लोपः सन्ताप असन्ताप विभक्तिकार्यकृते सन्तापः एवमेव सञ्ज्वरयति इति सञ्ज्वरः ज्वररोगे इति धातुः अस्ति समवसरपूर्वक ज्वरधातुः तस्मात् अपि णिच् प्रत्ययः सञ्ज्वर णिच् णिचः इ अवशिष्यते जनि जृष एकं गणसूत्रमस्ति तेन उपधः निषेधः जायते उपधः वृद्धिः निषेधः अन्यथा सञ्ज्वारः इति स्यात् जनि एकक्षणं तत् सूत्रं कथमस्ति गणसूत्रमस्ति जनि जृषत् जनि जृष नागच्छति वा जनि जृष अमन्ताश्च आदौ तु ज्वरधातुमपि चेक् कुर्मः ज्वर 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 न भवादि एव अस्ति तर्हि तदेव द्रष्टव्यं किमस्ति तद् महोदय यदि धातु पाठम् उद्घाट्य हम्म, तत्र अधो गत्वा तत्र
बहूनि गणसूत्राणि दत्तानि और तत्र एषा अयं सूत्रं गणसूत्रं दत्तं अस्ति खलु धातुपाठ जनी जिरुष इति। धातुपाठम् उद्घाटयतु महोदय। अत्र अस्ति, वदतु एकक्षणं। धातुपाठः, हा, अत्र कुत्र? न न महोदय, अत्र एड् फिल्टर्स् इति। हा हाँ, हाँ, अत्र हा हा। अधः गच्छतु महोदय, अधः अन्ते क्वचित् अस्ति महोदय गणसूत्राणि, तत्र दत्तम्। स्वार्थिकप्रत्ययः ग्रन्थः। किञ्चित् अत्र अस्ति महोदय गणसूत्राणि, अड्वान्स् आप्शन्स् किञ्चित् इतोपि अधः इदानीमेव दृष्टवती अत्र अस्ति भगिनि, हा अहम् अत्र गणसूत्र गणसूत्राणि। मिसेलेनियस् हाँ हाँ, अत्र अत्र पश्यतु महोदय, अत्र इदं सूत्रम् अस्ति। तर्हि एतत् किमर्थम् ओपन् अस्ति? क्लिक् हियर् हाँ, उपरि क्लिक्। गत्वा क्लिक् हियर् करोतु। तत्र पूर्वं हेडिंग मध्ये सेलेक्ट् कृत्वा हा। उपरि गच्छतु, क्लिक् हियर्। महोदय उपरि सेलेक्ट नीलवर्णेन नीलवर्णेन अस्ति खलु, तत्र कटिधातु तत्र नुदतु। हा, अत्र पश्यतु जनि, द्वितीयं हा, सूत्रम्। जनि जृषक्नसुरञ्जो मन्ताश्च ज्वल घटादयोषितः। तर्हि अत्र एकम् इतोपि कर्तुं शक्यते। ज्वरधातु कुत्रचित् अस्ति वा इति कंट्रोल फाइंड नास्ति वा? एकक्षणं। मित् मित् धातु अस्ति चेत् महोदय, मितः, मित् वा भवितुमर्हति, घटादयो मितः। आम् गणसूत्रम्, धातुसूत्रं घटादि विद्यमान सर्वधातः घटादिगणकार मित्तस्य फलं तु मितां ह्रस्व इत्यनेन णिच् प्रत्ययः। घटादिषु एषः धातुः ज्वर अस्ति वा इति द्रष्टव्यम्। नाम एतादृशाः उपायाः न इतः अपि वयं स्वीकर्तुं शक्नुमः। पश्यन्तु, वदामि वदामि अधुना इतोपि कुतः गृहीतुं शक्नुमः इदमित्थं तया नाम धातुपाठः अस्ति खलु। महोदय ज्वर त्वर श्रीवि अवि मवां तत्र न भवति वा? ज्वरद्वरश्रीनिवामुधाया ह्रस्वश्च प्रायः तत् अन्यत् कार्यं करोति वा इति भाति। अत्र निजन्तं प्रयोगं पश्यामः, तावदेव पश्यतु। ज्वरयति इति अस्ति खलु, बस यहाँ से मिल जाएगा, ये देखो। मितां ह्रस्व, बस बात खत्म। नाम मित्सु एषः धातु पठ्यते, अतः ह्रस्वः क्रियते, संज्वर। अच्तु कृतः एव संज्वरः इति रूपं सिद्धं भवति। यत्तु एतत्तु खण्डनमस्ति, तन्न अग्रे किमस्ति वैषम्य, एतत् सर्वमपि खण्डनमेव अस्ति, त्यज्यते। अस्तु, एषः तर्हि 57 श्लोकः। सन्तापस्य नामद्वयम् इतोपि पठितं। कश्चन प्रश्नश्चेत् वदन्तु मन्यः अद्यतनपाठं पुरस्कृत्य। सन्तापः वदतु महोदय, क्षम्यताम्। न महोदय, अन्तिमा पङ्क्तिः अस्ति महोदय समौ इति शब्दस्य कृते हम्म। किञ्चित् प्रपाद्यते महोदय। समौ समानार्थकौ समलिङ्गौ भावार्थकर्थ विधायिनौ इति खण्डनस्य अंशः समानार्थकौ। अस्ति मम। न न महोदय, अन्तिमा पङ्क्ति समौ, अत्र समौ नाम समौ। समानौ, समौ अर्थात् हाँ, समानार्थकौ समलिङ्गौ। परन्तु अस्य पूर्णार्थं भवान् तावता ज्ञातुं न शक्नोति यावता अत्र कः खण्डनविचारः अस्ति। यत्तु इत्यतः आरभ्य एतावत् पर्यन्तस्य विषयस्य सम्बन्धः अस्ति परस्परम्। अतः किन्तु किन्तु मूले महोदय सन्ताप संज्वर समौ इति। अच्छा, तद्विषये उक्तं समानार्थकौ वा? हा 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 हाँ हा, हाँ तद्विषये हाँ तर्हि हाँ तु एकक्षणम् एकक्षणम्। अत्र अस्ति समौ समानार्थकौ समलिङ्गौ। तद् एकक्षणं भावकर्त्राविधाय नमः समानार्थकत्व। हा, खण्डनांश एतावत् पर्यन्तम् अस्ति। सम्यक्, उत्तमं, सम्यक् भवता अवधानं कृतं। समौ अर्थात् समानार्थकौ नाम समलिङ्गौ, नाम द्वयोः समानः अर्थः अस्ति, अपि च लिङ्गमपि समानम् अस्ति, पुल्लिङ्गता अस्ति इति भावः। अर्थदृष्ट्या अपि समानौ स्तः, लिङ्गदृष्ट्या अपि समानौ एतौ शब्दौ स्तः इति भावः। सम्यक्। अस्तु अस्तु, इत्युक्ते महोदय सम इति अत्र अकारान्तशब्दः अस्ति। आमामां, सम उपसर्गः न, समः तुल्यार्थकः। अकारान्त, हाँ अकारान्तशब्दः अस्ति, आम् आम्। तस्य द्विवचनं। तस्य अन्येपि अर्थाः भवन्ति, वर्षं, संवत्सरं।
हाँ, द्वे सन्तापस्य इत्युक्ते द्वे सन्तापस्य नामनि एते स्तः इति भावः। आम् आम् यथा उपरि अपि अस्ति खलु द्वे अग्निकणस्य द्वे के नामनि इति भावः। यथा नामलिङ्गानुशासनं पठन्तः स्म खलु तद् अध्याहारेण अर्थः पूर्णे। अस्तु अस्तु तत्र मम अग्निकणस्य स्फुल्लिङ्गपर्यन्तं सन्तापः सञ्ज्वरः सन्तापस्य अर्थः आम् आम्। एवम्। तद् मया सरलतया अत्रापि यथा तत् मयादौ लिखितं नाम अधुना पञ्चज्वालायाः नामानि द्वे अग्निकणस्य नामानि द्वे सन्तापस्य नामानि वर्तन्ते इति भावः। अस्तु अस्तु अ, ज्वा तत्र ज्वाला इति अग्निकिला इति अग्निकिलायाः नाम अस्ति किल महोदय? ज्वालायाः नामानि इति लिखितं तदपि अग्निकणः एव अस्ति किल? न हा परन्तु अग्निकणः किञ्चित् पृथक्तया दृश्यते खलु नाम अग्निः एव सः। एवं वा? अस्तु यथा महोदय चिङ्गारी इति अस्तु अग्निकणः। अस्तु अस्तु आङ्ग्ले कश्चन स्पेशल् सेपरेट् शब्दः स्यात् वा न ज्ञायते। हा फैर् स्पार्क्स् हा अस्तु हा अपि च प्रायः महोदय तद् द्वयोः इति किमर्थं लिखितं वह्नेः द्वयोः द्वयोः इति कस्मिन् अर्थः अस्ति अत्र? द्वयोः ज्वालकीलौ नाम ज्वालशब्दः कीलशब्दश्च द्वयोः लिङ्गयोः भवति। ओ द्वयोः लिङ्गयोः पुल्लिङ्गे भवति स्त्रीलिङ्गे स्त्रीलिङ्गे च। अस्ति परन्तु तत् कथम् अवगम्यते तत्र द्वयोः अर्थः पुल्लिङ्गे स्त्रीलिङ्गे अस्ति नपुंसकलिङ्गे नास्ति इति? तदर्थं पूर्वम् हम्म। आरम्भे आ मम अस्तु अस्तु ग्रन्थे लिङ्गपरिचयः कथं प्राप्तव्यः इति अस्तु अस्तु ओ तत्र उक्तं किल अस्तु पत्रिकायाः अवगत श्लोकाः यथा पश्यन्तु। वह्नि इति पुंलिङ्गे ज्वाला कीला इति द्वयोः लिङ्गयोः भवति अपि च शिखा इति स्त्रियाम् एवं वा हेतिः इति न न वह्नेः ज्वालायाः इमानि नामानि सन्ति इति भावः। वह्नि तु एवं वह्निशब्दस्य तु अत्र चर्चा एव नास्ति। वह्निशब्दः तु नास्ति अग्निपर्यायवाचकः। अस्तु अस्तु वर्चि अ, वर्चि हेतिः शिखा न न स्त्रियाम् न पश्यन्तु एवं वा पश्यन्तु वह्नेः ज्वाला कीला इति वदामि एकवारं। वह्ने लिङ्गद्वये वह्नेः ज्वालकीलौ ज्वाला कीला अर्चिः हेतिः शिखा इमानि नामानि भवन्ति इति सामान्यः अर्थः। कयोः नाम वह्नेः ज्वालायाः इमानि नामानि सन्ति। तत्र द्वयोः ज्वालकीलौ नाम ज्वालशब्दः कीलशब्दश्च द्वयोः लिङ्गयोः भवति। स्त्रीलिङ्गे अपि भवति नपुंसकलिङ्गे अपि भवति। तत्रैव तत्र पूर्वं सूत्रम् अस्ति किल तत्र मिथुने तु द्वयोरिति इति उक्तम् अतः पञ्चमः श्लोकः अस्ति त्रिलिङ्ग्यां आम् आम् त्रिलिङ्ग्यां त्रिषु त्रिषु इति द्वयोरतु पदं मिथुने तु मिथुनं च पुरुषस्य द्वयोरिति स्त्रियः च एव भवति। अस्तु अस्तु पुरुषस्य अवगतम् नपुंसकस्य स्त्रियः वा नपुंसकस्य मिथुनं न भवति अतः लिङ्गनियमः पूर्वमुक्तः अस्ति। आम् आम् सत्यम् अस्तु महोदय अधुना तु स्पष्टतया वक्तव्यं द्वयोः इत्युक्ते कस्य इति तत्र तु स्पष्टमस्ति तर्हि द्वयोः लिङ्गयोः ज्वालकीलौ भवतः अपि च चिः हेतिः चिहि हेतिः शिखा शिखा स्त्रियाम् एते स्त्रीलिङ्गे भवन्ति इति भावः। अपि च पुनश्च महोदय वह्नेः व्याख्याने ज्वालायाः इमानि नामानि सन्ति इति भावः। पुनश्च व्याख्याने अर्चि इति नपुंसकलिङ्गे अपि प्रयोगः भवितुमर्हति। आम् तत् अन्येषां मते अमरकोशकारः तु स्त्रीलिङ्गे वदन्नस्ति खलु अतः आम् अन्येषां मते चेत् तदपि गृहीतुं शक्नुमः यथा लिङ्गं लोकात् इत्यपि अस्ति। कोशादेव सर्वात्मना लिङ्गनिर्धारणं भवति इति नास्ति। लिङ्गानुशासनमेव लिङ्गनिर्धारणं करोति इत्यपि नास्ति। लिङ्गं लोकात् अपि भवति इति अस्ति। यतः प्रयोगः लोके अस्ति ग्रन्थे नास्ति। ग्रन्थे तु पश्चात् आगतः आदौ लोके अस्ति प्रयोगः।
समीचीनं मन्यः। बहु समीचीनं महोदय, अस्तु धन्यवादः। महोदय। अस्तु मन्यः। तर्हि मङ्गलाचरणं कुर्मः। ॐ विश्वानि देवसवितर्तुरितानि परासुव यद्भद्रं तन्न आसुव वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अस्तु यस्य ज्ञानदया सिन्धोरगाधस्यानघावुना सेव्यतामक्षयो धीरासश्रिये चामृताय च। एवञ्च अमरकोशः इत्याख्यस्य ग्रन्थस्य अस्माकं क्रमे षट्पञ्चाशः एषः श्लोकः, एषः पाठः, षट्पञ्चाशः अपि च सप्तपञ्चाशः च एषः श्लोकः प्रथमस्य स्वर्गवर्गस्य सम्पन्नः। अग्रिमे पाठे अग्रिमं विषयमादाय पुनः उपस्थितः भविष्यामि। तावता नमः सर्वेभ्यः, भवद्भ्यः, श्रोतृभ्यः, नमः। धन्यवादः।